अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्। अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। असाध्यं साधको देव असाध्यं तं किं वद। रामदूतकृपा सिन्धु मम कार्यं साधयेत्।